छात्राः नवमकक्षायां भवतां पुनः स्वागतम्। अद्य वयं नवमकक्षायाः द्वितीयं पाठं पठामः। द्वितीयपाठस्य नाम अस्ति स्वर्णकाकः। पाठस्य नाम स्वर्णकाकः। एषः पाठः श्री पद्मशास्त्री महोदयेन रचितात् विश्वकथाशतकं नामकात् कथासङ्ग्रहात् स्वीकृता अस्ति। अस्मिन् विश्वकथाशतकसङ्ग्रहे विभिन्नानां देशानां लोककथाः सङ्गृहीताः वर्तन्ते। प्रस्तुतः पाठः स्वर्णकाकः। एषः पाठः बर्मादेशस्य लोककथायाः संग्रहः वर्तते। अस्मिन् पाठे वयं लोभस्य दुष्परिणामान् पश्यामः, एवमेव त्यागस्य सत्परिणामान् अपि पश्यामः। एतया कथया सारः लभ्यते यत् मनुष्येन लोभस्य वशं न गन्तव्यं। कदापि मनुष्यः लोभाविष्टः न भवेत्। मनुष्यस्य जीवनस्य सार्थक्यं त्यागे एव अस्ति। त्यागेनैकेन अमृतत्वम् आहुः इति जानीमः वयम्। My dear students, welcome to class 9th second lesson. The name of the second lesson is Swarnakakaha. That means Swarna means gold. Kakaha means crow, golden crow. This story is taken from Vishwakatha Shatakam. This is written by Shri Padma Shastri. In this Vishwakatha Shatakam, Shastri ji has collected the stories from the different countries. These are the folk stories of the different countries. The present one, Swarnakaka, is the story from the Burma. In this story, we understand the negative effects of the greedy person, what the negative things a greedy person gets, and the best thing in the life is to be sacrificed. Best thing in life is sacrificing. Sacrificing gives the utmost happiness, which Indian philosophy always tells. So, this is the moral we have to take for the life, that we should never be greedy and we should be always ready to sacrifice. Today, as it is being online class, instead of going for the model reading and follow-up reading in complete lesson, I will take it para by para. First paragraph I will read and I will explain in a simple Sanskrit. Later, I will tell you the meaning of this paragraph in English. Afterwards, we will discuss some grammar parts. So, please bear with me that we will be moving little slow. And any doubts, you are always welcome to ask. Here we go. पुरा कस्मिंश्चित् ग्रामे एका निर्धना वृद्धा स्त्री न्यवसत्। तस्याश्चैका दुहिता विनम्रा मनोहरा चासीत्। एकदा माता स्थाल्यां तण्डुलान् निक्षिप्य पुत्रीम् आदिदेशा। सूर्यातपे तण्डुलान् खगेभ्यो रक्ष। किञ्चित् कालात् अनन्तरम् एको विचित्रः काकः समुड्डीय ताम् उपजगाम। कस्मिंश्चित् एकस्मिन् ग्रामे एका वृद्धा वसति स्म। सा वृद्धा
अतीव निर्धना आसीत्, अर्थात् तस्याः समीपे धनस्य अभावः आसीत्, धनमेव नासीत्। दरिद्रस्थितौ तस्याः वृद्धायाः जीवनं चलति स्म। तस्याः वृद्धायाः एका दुहिता, दुहिता नाम पुत्री, एका पुत्री आसीत्। पुत्री कीदृशी आसीत्? अतीव मनोहरा, अतीव सुन्दरी आसीत्। तथैव सा पुत्री विनम्रा आसीत्, विनयशीला च आसीत्। का विनयशीला आसीत्? वृद्धायाः पुत्री। एकदा माता स्थाल्यां तण्डुलान् निक्षिप्य पुत्रीम् आदिदेशाम्। एकस्मिन् दिने सा वृद्धा माता स्थाल्यां, पात्रे, पात्रविशेषे तण्डुलान् स्थापयित्वा पुत्रीम् उक्तवती, सूर्यातपे तण्डुलान् खगेभ्यो रक्षा। अतीव आतपः अस्ति, यत्र तण्डुलाः शुष्काः भवेयुः तादृशान् तण्डुलान् खगेभ्यः, खगः नाम पक्षी, पक्षिभ्यः, यतः तण्डुलान् बहिः स्थापयामश्चेत् पक्षिणः स्वयम् आगच्छन्ति, तथा आगच्छद्भ्यः पक्षिभ्यः एतान् तण्डुलान् रक्षा इति उक्तवती। इति उक्त्वा सा वृद्धा कुत्रचित् गतवती। किञ्चित् कालानन्तरं, स्वल्पसमयानन्तरम् एकः विचित्रः इति किमर्थं वदामः? यदि कृष्णवर्णः काकः आगच्छति चेत् सः विचित्रः न भवति, सामान्यः काकः भवति। एषः काकः विचित्रः आसीत्। किं वैचित्र्यम् इति अग्रे पठामः। अवगतम्? There was a village. In a village, an old lady lived in that village. That old lady was very poor. She had no money with her. With lot of difficulties, she was leading her life. That old lady, she had a daughter. That daughter was very pretty and she was very obedient too. Once that old lady told her daughter, "My dear daughter, I have kept rice grains in this plate. So keep this plate in the hot sun and protect these grains from the birds which are coming to eat them." Soon after she went away from there, a different, vichitraha, surprisingly, a different crow flew down and came there. You can see in the picture, the girl is protecting the grains. So the next paragraph. नैतादृशः स्वर्णपक्षो रजतचञ्चुः स्वर्णकाकः तया पूर्वं दृष्टः। तं तण्डुलान् खादन्तं हसन्तञ्च विलोक्य बालिका रोदितुम् आरब्धा। तं निवारयन्ती सा प्रार्थयत्, तण्डुलान् मा भक्षय। मदीया माता अतीव निर्धना वर्तते। स्वर्णपक्षः काकः प्रोवाच, मा शुचः, सूर्योदयात् प्राग् ग्रामात् बहिः पिप्पलवृक्षम् अनु त्वया आगन्तव्यम्। अहं तुभ्यं तण्डुलमूल्यं दास्यामि। प्रहर्षिता बालिका निद्राम् अपि न लेभे। नैतादृशः स्वर्णपक्षो रजतचञ्चुः स्वर्णकाकः तया पूर्वं दृष्टः. This kind of crow was not seen by that girl because this was having swarnapakshaha. The wings were made up of gold. Rajata chanchuhu, the beak was made up of the silver.
Swarnakakaha, it was a golden crow. Because of such a crow was not seen by that girl. Tam tandulan khadantam hasantancha vilokya balika roditumarabda. This crow came and started eating the rice grains, and it was smiling too. So looking at this crow, this girl started crying. Tam nivarayanti sa prarthayat. She was avoiding that crow to eat the rice, and she was requesting, Tandulan ma bhakshaya. Please don't eat these rice grains. Madiya mata ativa nirdhana vartate. My mother, she is very poor. Swarnapakshaha kakaha provacha. But this golden crow replied her, Ma shuchaha, don't worry. Suryodayat prag gramad bahihi pippala vriksham anutvaya agantavyam. Before the sun rises, there is at the end of the village, there is a peepal tree. Please come near to that peepal tree. Aham tubhyam tandula mulyam dasyami. I will pay for this rice grains to you in the morning. Praharshita balika nidramapi na lebe. But this girl was very happy that she is going to get money. So she could not sleep in that night. So these two paragraphs we will see the grammar points. निर्धना वृद्धा. वृद्धा इति विशेष्यं, निर्धना इति विशेषणं. दुहिता इति विशेष्यं. दुहिता नाम पुत्री. दिस इज द डॉटर. तस्य विशेषणं विनम्रा दुहिता. विनम्रा इति विशेषणं. द्वितीयं विशेषणं मनोहरा. मनोहरा विशेषणं. दुहिता इति विशेष्यम्. खगेभ्यो रक्षा. तंडुलान खगेभ्यो रक्षा. अर्थात लोट लकारे पंचमी विभक्त्याः भवति. उपपद तत्पुरुषः भवति. अत्र उपपद विभक्तिः अस्ति. यत्र लोट लकारः पंचमी विभक्तिः रक्षा. विचित्रः काकः. काकः विशेष्यं. विचित्रः इति विशेषणम्. नैतादृशः. न एतादृशः, नैतादृशः वृद्धिसन्धिः. स्वर्णकाकस्तया. स्वर्णकाकः अधिकं तया. स्वर्णकाकस्तया विसर्गसन्धिः. खादन्तं. खाद अधिकं शत्रुप्रत्ययः. हसन्तं. हस् अधिकं शत्रुप्रत्ययः. विलोक्य. वि अधिकं लोक अधिकं ल्यप् प्रत्ययः. रोदितुं. रुद् अधिकं तुमुन् प्रत्ययः. निवारयन्ति. नि अधिकं वार् अधिकं शत्रु प्रत्ययः. निर्धना इति विशेषणं. माता इति विशेष्यम्. स्वर्णपक्षः काकः. काकः विशेष्यं. स्वर्णपक्षः इति विशेषणं. प्रोवाच. प्राधिकम् उवाच. शुचः नाम दुःखम् अनुभवति. सूर्योदयः. सूर्य अधिकम् उदयः. सूर्योदयः गुणसन्धिः. ग्रामात् बहिः. ग्रामात् अधिकं बहिः. ग्रामात् बहिः व्यञ्जनसन्धिः. वर्गस्य प्रथमवर्णस्य स्थाने तृतीयवर्णस्य आगमः. अनु इति अनु इति अव्ययस्य प्रयोगे वृक्षम् इति द्वितीयविभक्त्याः प्रयोगः भवति. दास्यामि. दा अधिकं लृट् लकारः. प्रहर्षिता बालिका. बालिका विशेष्यं. प्रहर्षिता इति विशेषणम्.
एवं स्पष्टं जातम् इति चिन्तयामि। अग्रिमकक्षायाम् अग्रिमं पाठं पठामः। धन्यवादाः।